बीजाय नमः। ॐ जवाकुसुमसङ्काशं काश्यपमहादिति धन्तारि सर्वपापघ्नं प्रणतस्मै श्रीदिवाकरम्। ॐ सूर्यदेवाय नमो नमः। सूर्यनारायण। दधिछङ्कतुशराभ्यं क्षीरोद्वन्नं शम्भवं नमामि शशिनं मुक्तं शम्भवं कूटभूषणं। ॐ चन्द्रदेवाय नमो नमः। धरणिगर्भसम्भूतं विद्युतकान्तिसमप्रभं कुमारशक्तिहस्ततं मङ्गलं प्रणम्यः नमो नमः। प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुद्धं सम्यं सम्यगुणपेतं तं बुद्धं प्रणम्यः नमो नमः। देवानां च ऋषीणां च गुरुकाञ्चन सनिभं विद्याभूतं त्रिलोकसं नमामि बृहस्पतिस्य नमो नमः। हिमकुन्दं गुणलाभं दैतानां परमगुरु सर्वशास्त्रं प्रवाक्तरं भार्गवं प्रणम्यः नमो नमः। नीलाञ्जनं समभासं रविपुत्रजमागर्जं छायामार्तण्डसम्भूतं शनिश्चराय नमो नमः। अर्धकायं महावीर्यं चन्द्रादित्यं विमर्दनं सिंहिकागर्भसम्भूतं राहुं प्रणम्यः नमो नमः। पलाशपुष्पसकाशं तारकाग्रहमस्तकं रौद्ररौद्रत्वं घोरं प्रणम्यः नमो नमः। नमो नमः नमो नमः। इति विद्याभ्यासं मुखद्गीतं च पठेत सुष्माहितं दिवारात्रवापि विघ्नशान्ति भविष्यति। सर्वनर्वग्रहशान्त्यर्थे ऐश्वर्यमतुलं तेषां सर्वप्रशमजातिव्यासभूतं न संशयम्। ॐ नमो नमः जगतानन्दकन्दाय नीलाचलनिवासाय नीलाचलनिवासाय नमो नमः नमो नमः नमो नमः नमो नमः नमो नमः नमो नमः नमो नमः। शान्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभ्यं लक्ष्मीकान्तं कमलनयनं योगिविधानगम्यं वन्दे विष्णुं भवभयहर सर्वलोकैकनाथम्। ॐ जय जगन्नाथ स्वामी नयनपथगामि भवतु मे भवतु मे भवतु मे।